श्रीगणेशाय नमः। श्रीरुद्राय नमः। अथ संक्षिप्त रुद्रीपाठः। अथ षडङ्गन्यासः। हरिः ओम। मनोज्योतिर्जुषतामाजस्य बृहस्पतिर्यज्ञमिमन्तनो त्वरिष्टं यज्ञगुं समिमं दधातु विश्वे देवास इहमादयन्तामों प्रतिष्ठ। ॐ हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम्म जिह्वा इव प्रवयामुज्जिहानाः प्रभानवः सिस्रतेनाकमच्छ। ॐ शिरसे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृतया जातमग्निं कविगुं सम्राजमतिथिं जनानामासन्न पात्रं जनयन्त देवाः। ॐ शिखायै वषट्। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। ॐ कवचाय हुम। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् सम्बाहुभ्यान्दमति सम्पतत्रैर्द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वौषट्। ॐ मानस्तोकेतनये मानयायुखिमानो गोखुमानो अश्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। ध्यानम्। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्यं वशानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं भगवते श्री सांब सदाशिवाय नमः। हरिः ओम। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहम जानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री तृष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्याने नीयते भीषुभिर्वार्जिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ओम। सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात्तौ स भूमिगुं सर्वतस्पृत्वा ततिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायाश्च पुरुषः पादोष्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोषेहा भवत्पुनः ततो विक्वङ्गक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यम्
पशुंस्तासक्रे वायव्यान्नारण्याग्राम्याश्च ये तस्मात्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्मात् अजावयः तं जज्ञम्बरिः कि प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च ये यत्पुरुखं व्यदधुः कतिधाप्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमोरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैश्यः पद्भ्याङ्गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इधमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान् अबध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विददद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मण जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मी शपत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरि ओम ओम भू ओम भुवः ओम स्वः ओम मा नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वासन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्सस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जम्भयः सर्वाश्च जातु धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैन गुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखा गुं हेड ईमहे असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्जाम् जास्तते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्यस्य जा इखव आभुरस्य निखङ्गदिः जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तु विश्वतः अथौज इखुदिस्तवारे अस्मन्निधे हितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निसीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मान आयुखिमानो गोकुमानो अस्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे
ओम स्वः ओम भुवः ओम भूः हरिः ओम ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्र आभुवदूति सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिखुणः सखीनामविता जरित्रिणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः पर्जन्यो अभिवरिखतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणावाजसातौ समिन्द्रा सोमा सुविताय संजोः सन्नो देवी रविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः शोना पृथविनो भवानिक्षरा निवेशनी यच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्नान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवो यस्य छयाय जिन्वथ आपो जनजथाचनः यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्ष्यामहे धृते द्रिगुंहमा जोक्ते सन्दृशजीव्या संजोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्पत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्यस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः सतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओम स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओषधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः स्नप्थेस्थो विष्णोः शूरशि विष्णो ध्रुवोषि वैष्णववशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवश्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्
ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ॐ शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसिः निवर्तयाम्यायुखेनाद्याय प्रजननायराय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि पराशुभ जद्भद्रं तन्नयाशुभ ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि ॐ सर्वेखां वा एकवेदानां गुंरसो यस्साम सर्वेखाम् एवैनमेतद्वेदानां गुंरसेनाभिखिञ्चति हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वमजासि गर्भधम्म गायत्री तृष्टुप्जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्याने नीयते भीषुभिर्वार्जिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात्तौ स भूमिगुं सर्वतस्पृत्वा तिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमातो ज्यायाश्च पुरुषः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोषेहा भवत्पुनः ततो बिक्वं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यम् पशुंस्तासक्रे वायव्यान्नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्मात् अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुखं व्यदधुः कतिधाप्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमोरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान् अबध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवा
देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विददद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मी शपत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरि ओम ओम भू ओम भुवः ओम स्वः ओम मा नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वासन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्सस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जम्भयः सर्वाश्च जातु धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखा गुंहेड ईमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्जाम् जास्तते हस्त इखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्यस्य जा इखव आभुरस्य निखङ्गदिः जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तु विश्वतः अथौज इखुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निसीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरेखः मानस्तोकेतनये मान आयुखिमानो गोकुमानो अस्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ओम स्वः ओम भुवः ओम भूः हरिः ओम ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्र आभुवदूती सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता जरित्रिणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः पर्जन्यो अभिवरिखतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणावाजसातौ समिन्द्रा सोमा सुविताय संजोः सन्नो देवी रविष्टय आपो भवन्तु पीतये संजो रवि
विस्रवन्तु नः शोना पृथविनो भवानिक्षरा निवेशनी यच्छानः सर्मसप्रथाः आपोहिष्टामयो भुवस्नान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवो यस्य छयाय जिन्वथ आपो जनजथाचनः यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्ष्यामहे धृते द्रिगुंहमा ज्योक्ते सन्दृशजीव्या संयोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्पत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्यस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः सतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओम स्वस्ति न इंद्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओषधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः स्नप्थेस्थो विष्णोः शूरशि विष्णो ध्रुवोषि वैष्णववशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवश्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननायराय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि पराशुभ यद्भद्रं तन्नयाशुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि ओम सर्वेषां वा एकवेदानां गुंरसो यस्साम सर्वेषां एवैनमेतद्वेदानां गुंरसेनाभिखिञ्चति हरिः ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वमजासि गर्भधम्म गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु
येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्याने नीयते भीषुभिर्वार्जिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात्तौ स भूमिगुं सर्वतस्पृत्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्यायाश्च पुरुषः पादोष्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोषेहा भवत्पुनः ततो विख्वं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यम् पशुस्तासक्रे वायव्यान्नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्मात् अजावयः तं यज्ञं बर्हिः कि प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुखं व्यदधुः कतिधाप्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमोरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्याङ्गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान् अबध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विददद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मण जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मी शपत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरि ओम ओम भू ओम भुवः ओम स्वः ओम मा नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुं गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरुमा हि गुंसीः
पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जम्भयः सर्वाश्च जातु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखा गुंहेड ईमहे असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्जाम् जास्तते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्यस्य जा इखव आभुरस्य निखङ्गदिः जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तु विश्वतः अथौज इखुदिस्तवारे अस्मन्निधे हितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मान आयुखिमानो गोकुमानो अश्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ओम स्वः ओम भुवः ओम भूः हरिः ओम ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्र आभुवदूति सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता जरित्रिणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः पर्जन्यो अभिवरिखतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणावाजसातौ समिन्द्रा सोमा सुविताय संजोः सन्नो देवी रविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः शोना पृथविनो भवानिक्षरा निवेशनि यच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्नान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवो यस्य छयाय जिन्वथ आपो जनजथाचनः यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्ष्यामहे धृते द्रिगुंहमा जोक्ते सन्दृशजीव्या संजोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्पत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्यस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः
सुमित्रियान आप ओखधयः सन्तु दुर्मित्रयास्तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम सरदः सतं जीवेम सरदः सतगुं शृणुयाम सरदः सतं पब्रवाम सरदः सतमदीनाः श्याम सरदः सतं भूयश्च सरदः सतात्त हरि ओम स्वस्ति न इंद्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओषधीः पयो दिव्यन्तरिक्षे पयो धाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः स्नप्थेस्तो विष्णोः शूरशि विष्णो ध्रुवोषि वैष्णववशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवश्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय्यराय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि पराशुभ जद्भद्रं तन्नयाशुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि ओम सर्वेखां वा एकवेदानां गुंरसो यस्साम सर्वेखां एवैनमेतद्वेदानां गुंरसेनाभिखिञ्चति ओम शान्तिः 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 सुशान्तिर्भवतु सर्वा अरिष्ट सुशान्तिर्भवतु नमः पार्वतीपतये हर हर महादेव शंभो यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर अनेन कृतेन श्री रुद्रीपाठसहित रुद्राभिषेककर्मणा श्री भवानी शंकर महारुद्रः प्रियतां नमः ओम श्री सांब सदाशिवार्पणमस्तु हर हर महादेव हर हर महादेव हर हर महादेव शंभो ओम।